नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीवेदव्यास विरचितायाः श्रीमद्भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 25तमः श्लोकः अहमत्र पठामि। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्धासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। अथ श्लोकस्य अस्य पदच्छेदः। यदा ते मोहकलिलं बुद्धिः व्यतिरिष्यति तदा गन्धासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। अथ श्लोकस्य अस्य अन्वयः। यदा ते बुद्धिः मोहकलिलं व्यतिरिष्यति तदा श्रोतव्यस्य श्रुतस्य च निर्वेदं गन्धासि। अनन्तरं श्लोकस्य अस्य सारांशः भवन्तः शृण्वन्तु। भो अर्जुन, यदा ते प्रज्ञा आत्मानात्मविवेकशून्यतां तरणं करिष्यति तदा श्रोतुं योग्यस्य श्रुतपूर्वणां वेदार्थानां च विरक्तिं प्राप्नोति। धन्यवादः।